जो उद्देश्य हो एक बार मन में ले लीजिए कि इस उद्देश्य से हम अभिषेक कर रहे हैं। यही उद्देश्य द्वारा सांब सदाशिव सापरिवार देवता सहित गणेश अंबिकयोः वरुण देवता पूजन पूर्वक श्री सांब सदाशिव रुद्र देवता लिंगोपरि इक्षु रसेन द्वारा रुद्राभिषेक कर्म आदौ यथा लब्धोप उपचारैः पूजन सामग्री सहिताय पूजनम अर्चनम वंदनम रुद्राभिषेकम अद्य अहम करिष्ये वा कारयिष्ये। भगवान शंकर जी को स्पर्श करा करके गणेश जी के सामने समर्पित कर दीजिए। हरि ओम मा ओम जजग्रदो दूरमुदैति दैवं तदुसुतथैवैति दूरंगमं ज्योतिघं ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु। अस्तु संकल्पं परिपूर्णस्तु, संकल्प सिद्धिरस्तु। अस्तु संकल्पः परिपूर्णः, अस्तु संकल्पः परिपूर्णः। हाथ में एक चप्पू ले लीजिए, भगवान गणेश जी माता गौरी जी का ध्यान करें। हरि ओम हरि ओम ओम गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधेनान्त्वा निधिपतिगुं हवामहे वशो मम आहमजानि गर्भधम त्वमजासि गर्भधाम्मा अम्बे अम्बिकम्बालिके नमानैति कचन ससस्वकः शुभिदृगां काम्पीलवासनिम्। ओम भूर्भुवस्सुः श्री गणेशम्बिकाभ्यां नमः। ध्यायो ध्यानार्थी अक्षुष्पाणि समर्पयामि। भगवान गणेश जी माता गौरी जी के सामने वहां समर्पित कर दें। पुनः हाथ में एक चप्पू लेकर के भगवान वरुण देवता का ध्यान करें। जल के अधिष्ठात्र देवता वरुण देवता का ध्यान करें। हरि ओम मा ओम तद्वायामि ब्रह्मणा वन्दमान सदा सहस्रे यजमानो हवृभिः अहे जमानो वरुणेह बोधर्षगुं समान आयुः प्रमोखीः। ओम भूर्भुवस्सुः अपांपते वरुणाय नमः। ध्यायो ध्यानार्थे अक्षुष्पाणि समर्पयामि। कलश पे वहां समर्पित कर दें। पुनः हाथ में एक चप्पू लेकर के भगवान श्री नंदीश्वर देवता का ध्यान करें। हरि ओम मा ओम आयंगौः प्रसक्रमेद सदन्मातरं पुरः पितरं चाप्नस्वः। ओम भूर्भुवस्सुः नंदीश्वराय नमः। ध्यायो ध्यानार्थे अक्षपुष्पाणि समर्पयामि। यहाँ नंदी जी के पास भी समर्पित कर दें। पुनः हाथ में एक चप्पू लेकर के भगवान स्कंद खजानन भगवान का ध्यान करें। हरि ओम मा ओम जदगंद्रः प्रथमं जायमाना उदयासं दत्त्वा पुरी खातो सेनस्य पक्षा हिरण्यस्य बाहु उपस्त्यं महि जातं ते अर्वन्न। ओम भूर्भुवस्सुः स्कंदाय नमः खजाननाय नमः। ध्यायो ध्यानार्थी अक्षुष्पाणि समर्पयामि। पुनः हाथ में अक्षत फूल लेकर के भगवान श्री सीताराम भगवान श्री बालकृष्णाल के साथ में श्री सीताराम कनक बिहारी जी सरकार जी का ध्यान करें। हरि ओम ओम रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सुसीताया पतये नमः। श्री राम राम रघुनंदन राम राम श्री राम राम भरताग्रज राम राम श्री राम राम रणकरकस राम राम श्री राम राम शरणं भव राम राम। श्री रामचंद्र चरणौ मनसा स्मरामि श्री रामचंद्र चरणौ वचसा गृह्णामि श्री रामचंद्र चरणौ शिरसा नमामि श्री रामचंद्र चरणौ शरणं प्रपद्ये। ओम भूर्भुवस्सुः श्री सीतारामाभ्यां नमः। ध्यायो ध्यानार्थे अक्षपुष्पाणि समर्पयामि। भगवान सीताराम जी के सामने वहां लेकर के चढ़ा दीजिए। चले पुनः हाथ में एक फूल लेकर के भगवान शाम सदाशिव रुद्र भगवान का ध्यान करें। हरि ओम ओम नमः शंभवाय च मयुभवाय च नमः, शंकराय च मस्कराय च नमः, शिवाय च शिवतराय च। गंगा तरंगरमणीय जटाकलापम गौरे निरंतर विभूषित वाम भागम नारायण प्रिय मदंग मदापहारम वाराणसीपुरपतिं भज विश्वनाथम भज विश्वनाथम। वागर्था विषंपृक्तौ वागर्था प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ। ओम भूर्भुवः श्री श्याम सदाशिवाय नमः, सपरिवाराय नमः, सपरिकराय नमः। ध्यायोध्यानार्थे अक्षपुष्पाणि समर्पयामि। भगवान शंकर जी के ऊपर चढ़ा दे। सभी को चार बार सभी को दिखा दो, शंकर जी के ऊपर छोड़ दिए चार बार। हाँ, हाथ लगा लो बाबू। हरि ओम मा ओम त्रिपादोर्दौदत्पुरुषः पादो सेहा भवत पुनः ततो विखवं विक्रामशनानशनि अभि। ओम पाद्योः पाद्यं हस्त्योरार्घ्यं अर्घान्त्रेण आचमनीयं सर्वांगे स्नानीयं जलं समर्पयामि। आवाहित देवी देवताभ्यो नमः। अथ पयः स्नानं। धार बना करके दोनों जगह। हरि ओम मा पायः पृथिव्यां पाय ओषधीषु पयो दिव्यांतरिक्षे पयोधाः पयस्वतिः प्रतिशः सन्तु महिजाम। ओम विष्णोर्राजमसि विष्णोः स्वस्थे स्थो विष्णोः सोजस्य विष्णोध्रुवोऽसि वैष्णवामसि विष्णुवेतव। ओम भूर्भुवः श्री श्याम सदाशिवाय नमः, सपरिवाराय नमः, सपरिकराय नमः। पयः स्नानं समर्पयामि। पयः स्नानान्ते शुद्धोदक स्नानं। चलिए ओम दधिक्राभ्यणो अकारिखं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाग्र प्राण आयुगुंखितारिखत। ओम भूर्भुवः श्री श्याम सदाशिवाय नमः, सपरिवाराय नमः, सपरिकराय नमः। दधि स्नानं समर्पयामि। दधि स्नानान्ते शुद्धोदक स्नानं। शुद्धोदक स्नानान्ते थोड़ा सा घी। हरि ओम मा घृतं मिमक्षे घृतमस्य योनिषिते घृतो घृतमवश्य धाम अनुखवधामवह मादय स्वाहा कृतं वृखं वक्षः व्याम। साम सदाशिवाय नमः। घृत स्नानं समर्पयामि। घृत स्नानान्ते हरि ओम मा ओम मद्पादारितयते मधुचरन्त सिन्धवः मालवीर्णः सन्तोषधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुं रजः मधिधौरस्तु नापिता मधुमानो वनस्पतेर्मधुमाओ अस्तसूर्यः माद्वीर्गावो भवन्तु नः। मधु स्नानं समर्पयामि। मधु स्नानान्ते शुद्धोदक स्नानं। शक्कर लेकर हरि ओम मा ओम अपागुं रसमुदवयस गुं सूर्य संत गुं समाहितम अपागुं रसस्यं योरस्तम्भो गृह्णादमुपग्रहाय सिन्द्राय तुम दुष्टदमम्। श्याम सदाशिवाय नमः, सपरिवाराय नमः, सपरिकराय नमः। अथ शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते पंचामृत स्नानं। ओम पंचनद्यः सरस्वतीमपयन्ति स्रोतसः सरस्वती तु पंचध सोदेशे भवसरित पंचामृतं मया नीतं पयोदधिकृतं मधु। शर्करा च समायुक्तं स्नानार्थं प्रतिगृह्यताम्। पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते शुद्धोदक स्नानं शुद्ध से स्नान कराइए। ओम शुद्धबालः सर्पशुद्धबालो मणिबालस्त आश्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कृणाजाम अवलितारोद्रा नभो रूपाः पार्जान्याः। शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते अध वस्त्रोपवस्त्रम्। अब जो भी चढ़ाइएगा यहाँ कलश पैसे भेजेगा, कलश गणेश जी को और यहाँ तीनों जगह, ठीक है, स्पर्श करा के सभी। हरि ओम मा ओम सुजातोज्योतिखः सह शर्म बरूधम स्रवस्वः भासो अग्ने विश्वरूपगुं संव्यस्व विभावसु इवाश्वासाः परवीत आगा अत्सुश्रियान् भवति जायमानः तन्धीर सह कवयो उन्यन्ति शुद्धो मनसः देवयन्तः। वस्त्रोपवस्त्रं समर्पयामि। वस्त्रान्ते एकांग आचमनीयं जलं समर्पयामि। आवाहित देवी देवताभ्यो नमः। वस्त्रान्ते एकांग आचमनीयं जलं समर्पयामि। एक बार जल उसमें डाल दीजिए चम्मच से। एकांग आचमनीयं जलं समर्पयामि। चंदनं विलेपयामि। हरि ओम। सभी जगह एक एक चीज बस एक बार केवल ऐसे दिखा दीजिए, एक बार यहाँ कर दीजिए बस। एक एक बदल बदल के सभी को चढ़ा दीजिए। एक एक ले लीजिए, एक एक। हरि ओम मातां गन्धर्वाय खनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामौषधि सोमो राजा विद्वान् क्षमादमुच्यतो गन्धर्वस्त्वा विश्ववसोः परिदधातो विश्वस्य रिष्टि जजमानस्य परधीर्षर्नरी इज्जितः मित्रवरुणोत्तरदः परिदधातु दुर्वीणधर्मणः विश्वस्य रिष्टि जजमानस्य परधीर्षर्नरी इज्जितः। चंदनं विलेपयामि। चंदनान्ते अलंकारान्ते अक्षतान यहाँ सफेद अक्षत बाकी चढ़ाइए अक्षत। ओम अक्षन्न ओम काण्डात् काण्डात् परोर्हन्ते पारुखः पारुखस्परि एवानो दूर्वे प्रतनु सहस्रेण सतेन च दूर्वाङ्कुरान् सुहृतान् मृतान् माङ्गल्यप्रदान् आनीहितास्त्वं पूजार्थं गृहाण परमेश्वर। दूर्वाङ्कुरान् समर्पयामि। दूर्वाङ्कुरान्ते अध सिंदूर लेकर के थोड़ा वहाँ गौरी जी के पास में चढ़ा दीजिए। हरि ओम मा ओम सिंधूरिव प्रध्वने सुघनाशोपात प्रमीयः पतयन्ति जवाः घृतस्य धारा अरुको न बाजी काष्ठान् भिन्दन्नूर्मिभिः पिन्वमानः सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यतां। सिन्दूरं विलेपयामि। सिन्दूरान्ते नानाप्रमलद्रव्याणि ओम अहिरिव भोगैः प्रजयति बाहुं जायाहेतिं परिबाधमानः हस्तग्नो वायुनान विद्वान् पुमान् पुमग्गुं संपरिपाद पुष्वतः अबीरं च गुलालं च हरिद्रादिसमन्वितं नानापरमलद्रव्यं गृहाण परमेश्वर। नानापरमलद्रव्याणि समर्पयामि। ओम भूर्भुवस्वः आवाहित देवी देवताभ्यो नमः। नानापरमलद्रव्याणि समर्पयामि। अथ सुगंधित तेल इत्रं विलेपयामि। हरि ओम। ओम द्रुपदादिव मुमुच्चानः शिवानस्नादो मलादिव पूतं पवित्रेण वज्यमापः शुद्धयन्तु मयनसः। हरि ओम। हरि ओम। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् सुगंधित तैल इत्रं विलेपयामि। आवाहित देवी देवताभ्यो नमः। इत्रान्ते धूपं दीपं प्राज्वाल्य धूपं प्राज्वाल्य हरि ओम। ॐ दूरशदूर्वधूर्वन्तं दूर्वतं योष्मान् दूर्वतितं दूर्वयं वयं दुर्वामः देवानामसि वनितमगुं सुस्मितमं पपृतमं जुष्टदमं देवहूतमं ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ऊरु तदस्यद्वैश्यः प्रभक्तुशूद्रो अजायत वनस्पतिरसोद्भूतो गण्ठाढ्यो गन्धोत्तमः आघ्रेया सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपम् आघ्रापयामि धूपान्ते प्रदक्षदीपम्। हरि ओम। मा चंद्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत इदगुंहभिः प्रजननं मे अस्तु दशवीरगुं सर्वगणगुं सुस्तै आत्मसनि प्रजासनि पशुसनि लोकसन्यभयसनिः अग्निः प्रजां बाहुलां मे करोतन्नं पयोरेतो अस्मासु धत्तः शार्जं चावर्तसंयुक्तं मुनिनायोजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापहं भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि निर्यात घोरात् दीपो ज्योतिर्नमोस्तुते। धूपम आग्रापयामि। रख दीजिए वही, एक बार जल गिरा दीजिए। और मेवा और मीठा वाला डब्बा ले आओ। हस्तौ प्रक्षाल, थोड़ा हाथ धो लीजिए जल डाल करके। हाँ, हस्तौ प्रक्षाल्य डिब्बा। एक गणेश जी के पास में, कलश के पास में, और एक वहाँ राम जी के पास में, एक यहाँ, चार जगह लगा। हरि ओम। ओम नाभ्या आसीदन्तरिक्षकुं शेषलौर्द्यौहौ श्यामवर्तत पद्भ्यां भूमृदिशः स्रोतात् तथा लोकान् अकल्पयन्। नैवेद्यं निवेदयामि, आहार भोज्यं समर्पयामि, भक्ष भोज्यं समर्पयामि। 5 बार जल दिखा। हरि ओम। ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पानीयमुत्रापोषणं जलं समर्पयामि। ओम आवाहित देवी देवताभ्यो नमः। ऋतफलानि ओम जाः फलनीजाय फला पुष्पाजाश्च पुष्पिणीः बृहस्पति प्रसोस्तास्तानो मुञ्चन्त गुंहसः। इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सबलावाप्तिर्भवे जन्मन् जन्मनि। ऋतफलान् समर्पयामि। फलान्ते एकांक आचमनीयं जलं समर्पयामि। एक बार जल। फलान्ते एकांक आचमनीयं जलं समर्पयामि। मुखवासार्थे एलालं संस्फलताम्बूलपत्राण्य। हरि ओम। ओम ऊतसमासुद्रवतस्तुरन्यतः प्रणन्नवेरनवात प्रगढिनः सेनस्य बद्धजतो अङ्कसम्परिदधिक्रव्यणा सहोर्जात्तरित्रतः स्वाहा। मुखवासार्थे एलालं संस्फलताम्बूलपत्राणि समर्पयामि। आवाहित देवी देवताभ्यो नमः। श्रीगणेशनकाभ्यां नमः। अपाम्पते वरुणाय नमः। श्री सीतारामाभ्यां नमः। शापरिवाराय नमः। शापरिकराय नमः। अध मुखवासार्थे एलालपुष्पताम्बूलपत्राणि ओम तस्मासोदरावतस्तुरन्यतः प्राणन्नावे रनावात प्रगतिनः सेनस्य बद्धजतु अंक संपरिदधिक्राभ्यण सहोर्जातरित्रतः स्वाहा। मुखवासार्थे एलालपुष्पताम्बूलपत्राणि समर्पयामि। श्री शाम्ब सदाशिवाय नमः। सापरिवाराय नमः। शापरिकराय नमः। ओम जदत्तं जत्पारादानं जदपोदं जाश्च दक्षिणाः तदग्निर्वैश्वकर्मणः शरदेभ्येषु नो दधत। हिरण्यगर्भगर्भस्थं हेमबीजं विभावशो अनन्तपूर्णफलदं यतः शान्तिं प्रियक्षिमे। कृतायाः पूजायाः साधुनार्थे द्रव्यदक्षिणां समर्पयामि। हस्तेन परिक्रमाम यानि काञ्च पापानि जन्मान्तर्गतानि च तानि श्रमाणि विनश्यन्तु। प्रदक्षिणां पदे पदे हस्तेन परिक्रमां समर्पयामि। अध मंत्रपुष्पांजलि प्रार्थयित। हाथ में अक्षत फूल लेकर के भगवान से प्रार्थना करें, हमारे पूजन को स्वीकार करें। हरि ओम मा ओम जुजनेन जुजन्यमयजन्तदेवास्तानि धर्माणि प्रथमान्य सन्नाते हनाकं महिमानः सचन्त्रयत्र पूर्वे साध्याः शान्तिदेवाः। ओम अरे बंदा हूँ शंभु भवानी के नंदन आनंद कंदली कंदपति जय। अरे दीनन दायक रीति सिद्धि की हे गण नायक मोपे पसीजे। बुद्धि के दाता गजानन आनन, बुद्धि के दाता गजानन आनन, मेरी कुबुद्धि सुबुद्धि करीजे। अरे मूषक वाहन छाड़े विनायक, पूजा में आयु के आशीष दीजे। मूषक वाहन छाड़े विनायक, पूजा में आयु के आशीष दीजे। हे वरुणाधिप ध्यान धरो, जग में जल जीवन देवन हरे। अरे कीजय कृपा अवनी तल पे पशु, मानव दानव हो ही सुखारे। सिंधु समेत लिए सरिता संग, सिंधु समेत लिए सरिता संग, दिव्य तरंग उमंग समारे। अरे जोरी के हाथ कहे याह दास, पधारो यहाँ जलनाथ हमारे। जोरी के हाथ कहे याह दास, पधारो यहाँ जलनाथ हमारे। शीश पे गंगा है कंठ भुजंग है, कोटि अनंग ले जावन वाले। अरे हाथ त्रिशूल है नासक शूल, वही डमरू के बजावन वाले। मृग छाले सुशोभित है कट पे, मृग छाले सुशोभित है कट पे, और भक्त की लाज बचावने वाले। अरे शंकर की महिमा है अपार, ये दानी बड़े हैं बड़े भोले भाले। शंकर की महिमा है अपार, ये दानी बड़े हैं बड़े भोले भाले। नाना सुगंध पुष्पाणि यथा कालो भवानी च, पुष्पांजलिर्मया दत्त गृहाण परमेश्वर। ओम भूर्भुवः श्री श्याम सदाशिवाय नमः। सपरिवाराय नमः। सपरिकराय नमः। प्रार्थना पूर्वक चरण कमलेषु अनंत कोटि मंत्रपुष्पांजलिं समर्पयामि। नमस्करोमि प्रणत प्रणमाम्यहम्। चढ़ा करके प्रणाम कर ले। दाहिने हाथ में जले लीजिए। अनेन कृत अर्चनेन पूजनेन पूजनाख्येन कर्मणः क्रमांग देवताः पूजनम अर्चनम वंदनम प्रियताम नमः। ओम शंकराय नमः। श्री विष्णवे नमः। श्री विष्णवे नमः। जल गिरा करके माथे से लगा लीजिए। थाली हमको दे दीजिए, आरती वाली उठा दीजिए, आरती। आरती वाली थाली हमको दे दीजिए। वहाँ सफेद कपड़ा उठा। हरि ओम। एक लोग डालते हैं, एक लोग इसको खिलाफ पकड़े, बीच बीच, ठीक ठीक। ऐसे पहले इसको बंद करो। पहले इसको बंद करिए, छिद्र बंद करिए। हाँ, हरि ओम। ओम भरिए, भरो। हरि ओम मा ओम भू ओम भुवः ओम स्वः। आप सीधे रखिए, ये डालते रहेंगे। हाँ, हरि ओम मा ओम भू ओम भुवः ओम स्वः ओम स्वः ओम भुवः ओम भूः। हरि ओम मा ओम गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वशो मम आहमजानि गर्भधम त्वमजासि गर्भधम। हाँ उठा लो, उसी में लगा दो, हो जाएगा। चलिए छोड़िए, ऊपर करिए। हाँ और ऊपर करिए, इस पर हाथ रख लीजिए और आगे होकर के दिक्कत ना पड़ेगी। ठीक, बस ठीक है, बस ठीक। चलिए हटाइए। हरि ओम मा ओम भूः ओम भुवः ओम स्वः ओम स्वः ओम भुवः ओम भूः। हरि ओम मा ओम गणानन्द्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वशो मम आहमजानि गर्भधम त्वमजासि गर्भधम। गायत्री त्रिष्टुप् जगति अनुष्टुप् पाङ्क्त्याशाः बृहत्षणिः काकवसोचेभ्यः साम्यान्तदव द्विपादाजाश्चतुष्पादास्त्रिपादाजाश्च खट्पादाः विछन्दाजाश्च च छन्दाः सूचेभ्यः साम्यान्तदवाशाः स्तोमाः सह छन्दस आवृताः सह प्रमारिकयः सप्तदैव्याः पूर्वे खां पन्थामनुदृश्य धीरा अन्नबालेभिरेरथियो नरसिमिन्न जजग्रदो दूरमुदैति दैवं तदुसप्तस्य तदैवैति दूरङ्गमञ्ज्योतिगञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तुज्येन कर्माण्यपसो मणिकीडोच्चतने किरणावन् तपिदधे खुधीराः जनपूर्वं दक्षमन्दः प्रजानन् तन्मे मनः शिवसङ्कल्पमस्तुज्यस्मिन् ऋजः सामजजगुंखे तस्मिन् प्रतिष्ठिता रतन भव्यवाराः तस्मै सर्वमोदं प्रजानन् तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिर्सवानि भजन्मनुख्यान्। नानीयते भेषु प्रवाजिन इवाहृत् प्रतिष्ठं जदचिरं च विष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशिरसा पुरुषः सहस्राक्षः सहस्रपादः स भूमिगुं सर्वप्रतिष्ठदशाङ्गुलाम्ब पुरुष एवेदगुं सर्वं जद्भूतं चक्षभाभ्यां मा उदामृतत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो जायांस्य पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं देवी त्रिपादोर्ध उदयत्पुरुषः पादोषेह भवत् पुनः ततो विक्रामशासनानसने अभि ततो विराज जायत विराजो अधिपूरुषः स जातो अत्यर्चत पश्चात् भूमिमधो पुरः तस्माज्जुतिना सर्वहुतः संभृतं पृखदाज्यां मा पशुस्ताचकृपाय नारायणग्रानाचजे तस्माज्जुतिना सर्वहुतारिचः सामानि चिग्निरे छन्दागुं तस्मात् जायत तस्मात् स्वा अजायन्त जेके चोभयादतः गावो हचग्निरे तस्मात् तस्मात् जाता अजावयः तं जम्बरहिक प्रोक्षन् पुरुषं जातं ग्रतः तेन देवा अयजन्त सद्धारिखय च जेज पुरुषं व्यदधुः कतिधा व्यकल्पयन्नामुखं किं स्यासीत् किं बाहु किमोरूपादाउचेति ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तस्य वैश्यः पद्भक्तिं शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्रात् वायुश्च प्राणश्च मुख दग्निरजायत नाभ्या आसीदन्तरिक्षगुंशेषलौर्जौहौशमवर्तत पद्भ्यां भूमृदिशः श्रोतात् तथा लोकान् अकल्पयन्नायत पुरुषेण विखदेव जदिनमदन् वसन्तोऽस्यासीदज्जं ग्रीष्महितमः शरद्धविः सप्तास्यासन् परिधाय स्त्रीः सप्तसमिधाः कृताः देव जन्तन्वान् अवधनन् पुरुषं पशुं माजुनेन जिन्यमयजन्त देवस्तानि धर्माणि प्रथमान्य सन्नादेहनाकं महिमानः सचन्द्रयत्र पूर्वे साध्याः शान्तिदेवाः अद्व्यः संभृतः पृथिव्यैरसा च विश्वकर्मणः समवतताग्रे तस्य तुष्टाब्दितद्रूपवेति तन्मृतसदे पदवमाजानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसः परस्तात् त्वमेव विद्युत्यातु मृतुमेति नान्यः पन्था विदते अनाया प्रजापति चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्त धीरास्तस्मिन् अतस्त्रभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्म ये रुचां ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्नाज त्वैवं ब्राह्मणो विद्यतस्य देवा असन्वसि श्रीश्च ते लक्ष्मीश्च पत्न्यां अहोरात्रे पार्श्वेन चित्राण्यरूपमस्मिनो व्याप्तं ईशन्निखाळा मुम्मैखाळा सर्वलोकं मैखाळा हरिः ॐ आशुः शिशानुवृषभो न भीमो घनघनः क्षोभणचर्षणे नाम्मा संक्रन्दनो निमिक एकवीरः शतगुंसेन अजय साकमिन्द्रः संक्रन्दनेन निमिकेण जिष्णुना जुत्कारेण दुच्चवनेन जिष्णुना तदिन्द्रेण जयत तसाध्वं जुधो नर युकुहस्तेन विष्णा सयुखहस्तैः सनिघङ्गि प्रपसि सगुं सृष्टा स युध इन्द्रो गणेन सगुं सृष्ट सोमपाबाहो सुतगुरधन्वा प्रतिहिता वीरस्तावृहस्वते परधीया रथेन मित्रा अबबाधमानः प्रभञ्जनसेन प्रमिडोज्जुधाज्यन् स्वाकमित्यविद रथानां मा बलवन्य अस्तवीरः प्रवीरः साधवान् वाजी सहमान उग्रः अभिवीरो अभिसतवा सहोजा जैत्रमिन्द्रतमातिष्ठ गोविदम् गोत्रविदं गोभिदं वज्रबाहुन् जयन्तमजप प्रमिडन्तमोजसा इमगुं स जाता अनुवीरयत्वमिन्द्रगुं सखायो अनुसगुं अभिगोत्राणि सहसा गाहमानोदयो वीरः सतमन्वरिन्द्रः दुच्चवनः पृतनाखाजोऽस्माकगुं सेना अवत प्रियतसो इन्द्र आसान्नेता बृहस्पति दक्षिणाज्ञः पुर एतु सोमा देवसेनानामभिभञ्जतेनं जयन्तेनं मरुतुं जन्तग्रह्मा इन्द्रस्य विष्णो वरुणस्य राजन्या आदित्यानां मरुतगुं सद उग्रह्मा। महामनसां भुवनच्यवानां गोखो देवानां जयतामुदस्थात ऊर्ध्वरिकयां भगवन्ना इधानिस्तवानां मकानां मगनागुंसि उदवृतहन्वाजिनां वाजिनान्यद्रथानां जयतां जन्तु घोघाः अस्माकमिन्द्रः समृते ख्वध्वजे खुस्माकञ्जा इकवस्ता जयन्तु अस्माकं वीरा उतरे भवन् तस्मा उदेवा अवताह वेगो अमीकाञ्चितं प्रतिलोभयन्ति गृहाणाङ्कन्नपरेः अभिप्रेह्यन्निदः स्तोकैरन्देनामित्रः तमसा सचन्तां मा अवसृष्टा परापतस्रव्यै ब्रह्म सगुंसिते गच्छन् मिद्रन्न प्रवद्य स्वामामिखान् कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्मजितो उग्रावः सन्तु बाहवोन्नदृगया यथा सता असौ जासेना मरुतः परेखां भेदिना ओजसस्पर्धमाना ताङ्गुह तत सम्पप्रतेन यथा मि अन्यो अन्नजाननद्रवाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मजितो स्वाहा शर्मजितो मर्माणि ते वर्मणाच्छादयामि सोमस्त्वाराताम् उरोर्बरीयो वरुणसे कृणोतु जयन्तं त्वानुदेवा मदन्तु हरिः ओम। ओम विभ्राज बृहत्पिबतु सौम्यं मदवायुरदधनवदब्बृहदाम्मा वादजूतो योऽभिरचतमनः प्रजाः पुपोख पुरुधाभिराजति उदित्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् येना पावकचक्षसा भुरण्यन्तं जनाौ अनुतं वरुणपशिषि दैव्यावद्वर्जु आगते तां प्रज्ञता यम्बेन चित्रं देवानां तां प्रज्ञता पूर्वदा विश्वदे मदा ज्येष्ठदातिं वरहि गदगुं सर्विदं मा प्रतीचीनं ब्रजनन्दो हसे धुनिमासुञ्जयन्तमनुया सुप्रतसे अयं येन चोदयति शङ्करभाज्योतिर्जरायु रजसोऽभिमाने इममपागुं सङ्गमे सुजुषसि सुन्नविप्रामतिभिरिहन्ति चित्रं देवानां मुदगादनीकञ्च चर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी आन्तरिक्षगुं सूर्य आत्मा जगततुकच आन इडाभिरभिदते सुसुतिभिसवान्नरः सविता देव एतु अपि जथा जुवानो मशथानो विश्वं जगदभिपतये मनीखा दजकचवृत्तहन्नुदुगा अभिसूर्य सर्वन्तदिन्द्रते वसे तरणे विश्वदसतो ज्योतिष्किदसि सूर्य विश्वमाभाषिरोचनं मा तत् सूर्यस्य देवत्वतन्महित्वं मया कृतो रविततगुं संजभाराजतेयुक्तः हरितः सदस्तादात्रेवासस्तनुते सिमस्मै तन्मित्रस्य वारुणस्य बीचक्षे।